ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डा सप्तमातरः विभूतिर्भूतिरैश्वर्यमणिमादिकमष्टधा अणिमा महिमा चैव गरिमा लघिमा तथा प्राप्तिः प्राकाम्यमीशत्वं वशित्वं चाष्टसिद्धयः उमा कात्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी रुद्राणी सर्वाणि सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डिकाम्बिका आर्या दाक्षायणी चैव गिरिजा मेनकात्मजा विनायको विघ्नराजद्वैमातुरगणाधिपाः अप्येकदन्तहेरम्बलम्बोदरगजाननाः कार्तिकेयो महासेनः शरजन्माषडाननः पार्वतीनन्दनस्कन्दस्सेनानीरग्निभूर्गृहः बाहुलेयस्तारकचिद्विशाखः शिखिवाहनः षाण्मातुरः शक्तिधरः कुमारः क्रौञ्चदारणः शृङ्गी भृङ्गीरिटिस्तुण्डी नन्दिको नन्दिकेश्वरः कर्ममोटी तु चामुण्डा चर्ममुण्डा तु चर्चिका इन्द्रो मरुत्वान्मघवा बिडौजाः पाकशासनः वृद्धश्रवाः सुनासीरः पुरुहूतः पुरन्दरः जिष्णुर्लेखर्षणः शक्रः शतमन्युर्दिवस्पतिः सुत्रामा गोत्रभिद्वज्री वासवो वृत्रः वृषा वास्तोष्पतिः सुरपतिर्बलारातिः शचीपतिः जम्भभेदी हरिहयस्वाराण्यमुचिसूदनः सङ्क्रन्दनो दुश्च्यवनस्तुराशान्मेघवाहनः आखण्डलः सहस्राक्षरिभुक्षास्तस्य तु प्रिया पुलोमजा शचीन्द्राणी नगरी त्वमरावती हय उच्चैः श्रवासूतो मातलिर्नन्दनं वनम्।